बंगलामुखी सूक्तम्। यां ते चक्रुरामे पात्रे यां चक्रनिस्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः कृकवाकावजेवा यां कुलीरिणम् अभ्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः रेकशफे पशुना मृभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः रमूलायां बलगं वा नराच्यां क्षेत्रे ते कृत्या मां चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः गार्हपत्ये पूर्वाग्ना उत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः सभायां यां चक्रुरघिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः सेनायां यां चक्रुः ऋष्वायुगे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्। यां ते कृत्यां कूपे वदगुः श्मशाने वा निचरन्तुः सद्यने कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः पुरुषास्थे अग्नौ एं कसुके च यां म्रोकं निर्दाहक्रव्यादं पुनः प्रतिहरामि ताम्। अपथेना जभारेणां तां पथेतः प्रहिणस्मसि अघीरो मर्या घीरेभ्यः संजभारा चित्या यश्चकार न शशाककर्तु शस्त्रे पदामण्डलीं चकार भद्रमस्मभयं भगौ भगवद्भ्यः कृत्यां कृतं बलगिनं मुलीनं शपथेयम् इन्द्रस्तं हन्तु महतावघेनाग्निं ऋविघ्य तवस्तया इति बंगलामुखी सूक्तम्।